एकः काकः अस्ति, काकस्य पिपासा अस्ति, काकः अत्र पश्यति जलं नास्ति, काकः तत्र पश्यति जलं नास्ति, काकः सर्वत्र पश्यति जलं नास्ति, काकः अन्यत्र गच्छति, काकः एकं घटं पश्यति, घटे किञ्चित् जलम् अस्ति, काकः जलं पातुं न शक्नोति, काकः एकम् उपायं करोति, काकः शिलाखण्डम् आनयति घटे स्थापयति, शिलाखण्डम् आनयति घटे स्थापयति, जलम् उपरि उपरि आगच्छति, काकः जलं पिबति, काकः सन्तोषेण गच्छति। धन्यवादः। मम नाम गरिमा।